ॐ केनापि प्रार्थना श्लोकाः उच्यते वा? वदामि वा? ॐ वागीशाद्यास्तु मनसः सर्वार्थानाम् उपक्रमे यन्नत्वा कृतकृत्यास्यस्तन्नमामि गजाननम् दोर्भिर्युक्ता चतुर्भिः स्फटिकमणिमयीमक्षमालां दधाना हस्तेनैकेन पद्मं सितमपि दशुकं पुस्तकं चापरेण भासा कुन्देन्दुशङ्खस्फटिकमणिनिभा भासमाना समाना सा मे वाग्देवतेयं निवसतु वदने सर्वदा सुप्रसन्ना ईश्वरो गुरुरात्मेति मूर्तिभेदविभागिने व्योमवद्व्याप्तदेहाय श्रीदक्षिणामूर्तये नमः। पठामि संस्कृतं नित्यं वदामि संस्कृतं सदा ध्यायामि संस्कृतं सम्यक् वन्दे संस्कृतमातरम्। ॐ कृपया यावत् शक्यं एतत् एतान् श्लोकान् अपि वयं पठामः। अहं पठामि, अन्म्यूट् कृत्वा वदन्तु, नो चेत् म्यूट् मध्ये एव वदन्तु, चिन्ता मास्तु। छन्दोज्ञ एकः अनुवदति चेत् अन्येषाम् अन्येभ्यः अपि लाभाय भवति। कृपया केनापि अनुवक्तुं शक्यते वा? अस्तु, सुधा महोदय। छन्दोज्ञानमिदम् ज्ञानमिदं भवात् भगवतो लेभे सुराणां गुरुः लेभे सुराणां गुरुः तस्मात् दुश्च्यवनः दुश्चवनः ततो सुरगुरुः सुरगुरुः माण्डव्यनाम्ना ततः माण्डव्यनाम्ना ततः माण्डव्यादपि सैतवस्ततः सैतवस्ततः ऋषिर्यास्कः ऋषिर्यास्कः ततः पिङ्गळः तस्येदं यशसा गुरोर्भुवि धृतम् भुवि धृतम् प्राप्यास्मदाद्यः प्राप्यास्मदाद्यः क्रमात् यः क्रमात्। अनन्तरं स्लैड्स् द्रष्टुं शक्नुवन्ति किल सर्वेपि? आं महोदय। आदिमध्यावसानेषु यरता यान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् यमाता राजभानसलगम् भानसलगम् स्यादिन्द्रवज्रा यदि तौ जगौगः उपेन्द्रवज्रा जतजास्ततो गौ जतजास्ततो गौ उक्ता वसन्ततिलका तभजा जगौगः पञ्चमं लघु सर्वत्र सप्तमं द्विचतुर्थयोः गुरुषष्ठं च पादानां
गुरुषष्टं च पादानां चतुर्णां स्यादनुष्टुभि चतुर्णां स्यादनुष्टुभिः श्लोके षष्ठं गुरुज्ञेयम् श्लोके षष्ठं गुरुज्ञेयं सर्वत्र लघुपञ्चमम् सर्वत्र लघुपञ्चमम् द्वितीयतुर्ययोर्हस्वम् द्वितीयतुर्ययोर्हस्वम् सप्तमं गुरुजान्ययोः सप्तमं गुरुचान्ययोः धन्योऽस्मि महोदय अत्र स्लो स्लैड् शो सेण्टर्स् एकक्षणम् अस्तु किञ्चित् मन्दं अस्तु उत्तमम् नमस्ते महोदय। नमस्ते महोदय आदिमध्यान्त वसनेषु the previous slide. कृपया उच्यतां पुनः सम्यक् न श्रूयते the आदिमध्यावसानेषु किम् वसनेषु ओके अस्तु अस्तु तर्हि वयं किञ्चित् गतवर्गस्य पुनस्मरणं कुर्मः आह्लादयति इति छन्दः छन्दस् इति सकारान्त नपुंसकलिङ्ग सकारान्त नपुंसकलिङ्गपदस्य सकारान्त नपुंसकलिङ्गपदस्य अर्थः आनन्ददायकः अक्षराणां विन्यासः इति परन्तु वस्तुतया यद्यपि तद् वयं वदामः महर्षयः कवयः प्रथमं छन्दः कथं भवेत् इति चिन्तयित्वा श्लोकरचना न कुर्वन्ति तद् सरलतया तेषां मुखतः आगच्छन्ति एव अनन्तरम् एव वयं पश्यामः सर्वं छन्दोबद्धं भवति इति परन्तु तद् इंट्यूटिव्ली ते कुर्वन्ति अतः एव कवयः इति ते भवन्ति इति अनन्तरं छन्दः इति वेदाङ्गः पिङ्गळाचार्यैः निरूपितं शास्त्रम् एतद् यद्यपि छन्दशास्त्रविषये अधिकाः ग्रन्थाः आसन् तथापि पिङ्गळाचार्यैः यद् निरूपितं शास्त्रं तदेव वयं अधुना पठामः गतवर्गे वयं मुख्यविषयः गतवर्गस्य मुख्यविषयः अस्ति अक्षरं नाम किम् इति तस्मिन् विषये किञ्चित् चर्चा अपि अभवत् स्वरः अक्षरस्य विवरणमस्ति स्वरः अथवा स्वरेण सह व्यञ्जनाक्षरं वा अक्षरम् इति वयं कथयामः छन्दशास्त्रे व्याकरणरीत्या किञ्चित् भिन्नं भवति परन्तु छन्दशास्त्रे स्वराक्षरं वा स्वरेण सह व्यञ्जनाक्षरं वा वयं तद् अक्षरम् इति कथयामः सिलबल इति आङ्ग्लभाषायां साधा उदाहरणार्थं सर्वाणि स्वराक्षराणि अ आ इ ई इति आरभ्य औ पर्यन्तम् अनन्तरम् अम् अः अपि तत्र आगच्छन्ति अनन्तरं विसर्गसहित अक्षराणि अपि अतः अनुनासिक सहित अक्षराणि अपि अम् अः इति
अनन्तरं स्वरेण सह व्यञ्जनाक्षरं ककारः वा गकारः वा चकारः वा अनन्तरं संयुक्ताक्षराणि अपि क्षकारः वा अथवा ककारः यथा वयं तवन्तप्रयोगः इति वदामः किल तत्र तादृशानि अक्षराणि अपि वयम् अक्षरम् इति वयं कथयामः। तस्मिन् विषये कोऽपि प्रश्नः अस्ति चेत् अधुना एव कृपया पृच्छन्तु, नो चेत् अहम् अग्रे सरामि। अनन्तरं द्विविधो छन्दः, अक्षरच्छन्दः अनन्तरं मात्राच्छन्दः इति अस्माभिः दृष्टम्। अक्षरच्छन्दः इत्यस्य अन्यनाम एव वृत्तम् इति। यद्यपि वयं साधारणतया वयं पश्यामः वसन्ततिलकावृत्तम् अथवा इन्द्रवज्रावृत्तम् इति, तद् एकः अक्षरच्छन्दः एव। अक्षरच्छन्दः एव सूचयति। अनन्तरं मात्राच्छन्दः इति इतोपि अन्यः मात्राच्छन्दः इति। तस्मिन् विषये वयम् अधिकं न पठामः, यद्यपि गतवर्गे किञ्चित् परिचयः अभवत्। मात्राच्छन्दः इत्युक्ते लघु अक्षर क्षम्यतां ह्रस्वाक्षराणाम् एककालं, दीर्घाक्षराणां मात्राद्वयम् इति वयं गणयामः। तावदेव ह्रस्वाक्षराणाम् एकमात्रा, दीर्घाक्षराणां मात्राद्वयम् इति। ह्रस्वाक्षराणाम् इत्युक्ते अ इ उ ऋ क क ग म प इति। दीर्घाक्षराणाम् इत्युक्ते पौ मौ अथवा मे ऐ ओ का इति दीर्घाक्षराणां वयं मात्रा द्वयं स्थापयामः, तावदेव। परन्तु तस्मिन् विषये अधुना पर्याप्तमेव। इतोपि अक्षराणां गणना कथं भवति इति। प्रथमं वयं किं कुर्मः इत्युक्ते, यदपि आदौ स्वरः अस्ति वा व्यञ्जनं तत् सम्पूर्णरीत्या तद् अक्षरं स्वीकुर्मः। अनन्तरं प्रति पदस्यापि प्रथमाक्षरं स्वीकृत्य अनन्तरं तस्मिन् अक्षरे यद् स्वराक्षरम् अस्ति तस्मात् स्वरात् आरभ्य अग्रिमस्वरपर्यन्तं वयम् एकम् अक्षरम् इति गणयामः। पुनः एकवारं वदामि, एकम् अक्षरं स्वीकुर्मः, प्रथमाक्षरं, तद् स्वराक्षरं वा भवतु स्वरेण सह व्यञ्जनाक्षरं वा भवतु, परन्तु तत्र वयं स्वराक्षरात् आरभ्य तस्मात् स्वराक्षरात् आरभ्य अग्रिमस्वराक्षरात् पर्यन्तं ये स्वराः ये व्यञ्जनानि वा यद्यपि अक्षराणि सन्ति तद् सर्वं वयम् एकमेव अक्षरम् इति गणयामः। We'll start with the first aksharam of the pada, of the word. That first aksharam can be a swaraksharam, right? It can be it can Agajanana Padmarkam. So A will be the first, it will be a swaraksharam. Gajanana Maharnisham, there Ig will be the first varna, but Ga itself, if you take Ga itself, that will be the first aksharam. So we'll count Ga. Then we will start with the swaraksharam there. We'll start with the swaraksharam of Ga, which is Akara. From that, we will go up to the next swaraksharam, but we will drop the first swara and we'll include that next swara. So like this, we'll keep counting. Padasyante yatha vyanjanam, kevalam vyanjanam bhavati. अर्धमकारः वा इन् वा भवति चेत् तद् वयं पूर्वस्मात् अक्षरात्
पूर्वाक्षरेण सह वयं गणयामः उदाहरणार्थम् अहं तत्र एकमेव विषयं वदामि शिवप्रेमपिण्डं भजे वक्रतुण्डम् इति अस्ति तत्र शि इति प्रथमाक्षरं तत्र शकारः इकारस्य संयोगः तत्र अस्ति शकारस्य इकारयोः संयोगः तत्र अस्ति तत्र वयं किं कुर्मः शि इति वयं गणयामः प्रथमाक्षरम् अनन्तरम् इकारात् आरभ्य अग्रिमस्वरपर्यन्तम् इत्युक्ते तत्र वकारः अकारः अस्ति ब इति शि ब इत्यस्मिन् अक्षरे बकारः अकारयोः संयोगः अस्ति अतः we'll start from e here up to a that is all included as one akshara so we'll drop that e because we've already counted it with she and then we'll just count im so we'll just count vakara and akara so that is counted as one akshara so for example if we take tundam tatra tu iti aksharam bhavati takara ukarayoho sanyogaha tu iti and then indam so we have counted that ukaraha with this aksharam no so we'll start with in id so dakaraha akaraha so up to that is one aksharam but because makaraha is at the end of the padam we will include it with the previous aksharam itself so although inda is one aksharam the last aksharam we will include that im also here so that becomes that entire thing because this im is orphaned it does not have a swarakshara with it so we'll just have to include it with the previous swarakshara so this is the rule here okay so count from one swara to the next swara but you will exclude the first swara you will include the next swara it is intuitive way of counting the way we normally count so if we count from 10 to 20 we usually will drop 10 we'll start from 11 right so it's just like that अनन्तरं समपादः विषमपादः पद्यकाव्ये पद्यम् इत्यत्र पादाः भवन्ति साधारणतया पद्यम् इत्युक्ते चतुर्षु पादेषु एकः क्वार्टर् इति वयं कथयामः तत्र चत्वारि पादाः भवन्ति पद्ये एकस्मिन् पद्ये चत्वारि पादाः भवन्ति साधारणतया वयं श्लोकः इति वयं वदामः परन्तु श्लोकः इत्युक्ते तत्र पद्यस्य विशेषणम् एव श्लोकः श्लोकः इत्युक्ते तत् इट् इस् अ स्पेशल टाइप ऑफ पद्यं which we will see later parantu normally we will say if there is any poem or any padyam we'll just call it a shloka parantu tadrisham छन्दशास्त्र रीत्या वयं केवलं पद्यम् इति कथयामः पद्ये प्रत्यस्मिन् वाक्यम् एकः पादः भवति पादद्वयात् अनन्तरम् एकदण्डं स्थापयामः अनन्तरं पादचतुष्टयात् अनन्तरं वयं दण्डद्वयं स्थापयामः तावदेव वयं पठितवन्तः इतोपि विषयः समपादः इत्युक्ते सर्वस्मिन् पादे अपि एकैकस्मिन् पादे अपि अक्षर संख्या समं भवति विषमपादः इत्युक्ते यथा वयम् इतः पूर्वं दृष्टवन्तः अविनमपमनय विष्णोः दमय मनः शमय विषय मृगतृष्णाम् इत्यस्मिन् श्लोके प्रतिपादे अपि अक्षरगणना भिन्नं भवति so each pada has a different number of aksharas so then it is called a vishamapada tavadev agre saramah tatra etat एषः विषयः अद्यतन वर्गस्य मुख्य विषयः लघु गुरु निर्णयः वयं कथं कुर्मः इति प्रथमं लघु अक्षरम् इत्युक्ते किं गुरु अक्षरम् इत्युक्ते किम् एतत्तु अक्षरस्य
Visheshanam bhavati. It is a descriptor of the aksharam that we have just talked about. So we learn to count the aksharas. Adhuna aksharasya visheshanam vayam kurmah. Laguhu guruhu iti. Laguhu iti sadharanataya U iti Angila bhashayaha U iti रूपेण वयं स्थापयामः. अर्धचन्द्र रूपेण भवति साधारणतया. तत्र मया पवर् पायिण्ट् मध्ये तत् सिम्बल् न प्राप्तम्, अतः अयं यु इति स्थापितवान्. यु अथवा चन्द्रः स्थापयामः. गुरुः इत्युक्ते डाश् रूपेण भवति, तदेव चिह्नं प्रथमम्. अनन्तरं लघुः, लघु अक्षरम् इत्युक्ते यत्र वयं ह्रस्वस्वरः ह्रस्वस्वरं वा ह्रस्वस्वरयुक्तानि अक्षराणि वयं पश्यामः चेत् तत्र वयं लघुः इति चिह्नम् उपरि स्थापयामः. अक्षरस्य उपरि वयं यु इति स्थापयामः. कदा इत्युक्ते ह्रस्वस्वरः यथा अ, इ, उ, ऋ, ल, अनन्तरं तावदेव. तत्र वयं केवलं यु इति स्थापयामः. अथवा ह्रस्वस्वरयुक्तानि अक्षराणि इत्युक्ते व्यञ्जनानि. तत्र स्वीकरोतु व्यञ्जनानि इति. इत्युक्ते किं? कि, सि, तु, मृ इति तादृशानि व्यञ्जनमपि अस्ति. ककारस्य ककार अकारयोः संयोगः अत्र इकार सकार इकारयोः संयोगः, अत्र तकार उकारयोः संयोगः, मकार ऋकारयोः संयोगः मृ इति. तत्र वयं पश्यामश्चेत् साधारणतया तत्रापि शार्ट् लेटर्स् एव ते सर्वे अपि तत्र वयं लघु इति स्थापयामः. विशेषतया गुरुः इत्यस्मिन् विषये एव अस्माकम् अवधानं भवेत्. कदा कदा गुरुः भवति इत्युक्ते प्रथमः नियमः सुलभः एव. यत्र यत्र वयं दीर्घस्वरं वा दीर्घस्वरयुक्तानि अक्षराणि वा वयं पश्यामः तत्र गुरुः स्थापयामः. डैश् इति अक्षरस्य उपरि वयं स्थापयामः. कदा? आ, इ, उ, ऋ, ए. संस्कृते ए इति दीर्घाक्षरमेव, ह्रस्वः नास्ति. अनन्तरं ऐ, ओ, औ. अनन्तरं दीर्घस्वरयुक्तानि अक्षराणि अपि. यस्मिन् अक्षरे दीर्घस्वरः अन्तर्युक्तः भवति तत्रापि वयं गुरुः एव स्थापयामः. जा, लि, नु, तृ, ये, चो, पौ. तत् उदाहरणार्थं मया दत्तं. तत्र द्वितीयनियमः किञ्चित् विशेषनियमः. द्वितीय, तृतीय, चतुर्थनियमः किञ्चित् विशेषनियमः. अवधानेन शृण्वन्तु कृपया. तत्र यत्र अनुस्वारः वा विसर्गः वा दृश्यते तत्र गुरुः एव भवति. गम्, कः, दः, बः, बम् तादृशानि कुत्रापि यत्र अनुस्वारः वा विसर्गः वा दृश्यते तत्र गुरुः एव भवति. अनन्तरं तृतीयनियमः इतोपि किञ्चित् क्लिष्टकरनियमः. तत्र एव वयम् अधिकं किं वदामः, तत्र एव दोषाः भवितुम् अर्हन्ति. ह्रस्वस्वरात् अनन्तरं यथा संयुक्ताक्षरं भवति चेत् ह्रस्वस्वरात् अनन्तरं संयुक्ताक्षरं भवति चेत् तत् पूर्व ह्रस्वस्वरः गुरु अक्षरं भवति. यद्यपि ह्रस्वस्वरस्य लघु चिह्नम् एव भवति, तस्य अनन्तरं यथा संयुक्ताक्षरम् अस्ति चेत् तत्र तद् लघुः गुरु भवति. कथं?
कृष्णः इति अस्ति तत्र इष्णः इति संयुक्ताक्षरम् इष्णः इति किमर्थं संयुक्ताक्षरम् इत्युक्ते more than two consonants, usually more than one consonant rather. So two or more consonants with the swara forms a consonant, right? So ish forms a samyuktakshara. So tatra shakaraha, nakaraha, akaraha, visargaha. ये सर्वे अपि मिलित्वा एकम अक्षरम परंतु तस्मात् अक्षरात् पूर्वात् अक्षरं कृ इति सद् ह्रस्वस्वरः एव परन्तु इष्णः इति संयुक्ताक्षरम् इति कारणात् कृ इति गुरुः भवति। पुनः अहं वदामि यथा वयं संयुक्ताक्षरं पश्यामश्चेत् तस्मात् पूर्वं यथा ह्रस्वाक्षरम् आगच्छति चेत् तद् ह्रस्वाक्षरं गुरुः तद् लघुः न गुरुः भवति। So once more in English, if there is a complex a samyuktakshara, even though if the previous letter appears to be a laghu aksharam, it will become a guru aksharam just because it is coming before, it is preceding a samyuktaksharam. तत्रापि कृपया पश्यन्तु युक्तः इति अस्ति इक्तः इत्यत्र एतत् संयुक्ताक्षरम् इक् ककारः तकारः अकारः विसर्गस्य संयोगः इक्तः इति। यद्यपि यु ह्रस्वाक्षरम् अस्ति अतः नियमम् अनुसृत्य साधारणतया लघुः एव भवेत् परन्तु इक्तः इति संयुक्ताक्षरम् इति कारणात् तस्मात् पूर्वं यु इत्यस्य गुरुः भवति। This is the most important and most probably confusing rule to remember. प्रश्नः अस्ति चेत् कृपया अधुना एव पृच्छन्तु। वयं किञ्चित् अभ्यासं कुर्मः सुलभं भवति एव। But I also found it difficult, but Krishnaha, Ishnaha is तस्मिन् विषये अहं वदामि। इष्णः इति अस्ति किल इष्णः रोहिणी महोदया पृच्छति इष्णः इति। So this kr becomes guru. It was supposed to be a laghu aksharam, but it became guru just because there is ishnaha. Ishnaha itself, if you look at it, it is a guru aksharam because there is visarga. So yatra visarga agacchati tatra guru aksharam bhavati. Parantu स्वीकरोतु कृष्ण इति अस्ति संबोधन प्रथमायाम् अस्ति हे कृष्ण इति अस्ति श्री कृष्ण गोविंद हरे मुरारे इति श्लोकमस्ति किल कृष्ण इति अस्ति तत्र संबोधन प्रथमायाम् इष्ण एव परन्तु इष्ण इति लघु अक्षरं भवति the samyuktaksharam itself can be laghu or guru but the aksharam before the samyuktaksharam is always guru. Let me repeat, samyuktaksharam can be laghu or guru parantu tasmat purvam yad aksharam asti tat sada guruhu eva. So antima niyamah padasya ante hrasva swaraha tatra साधारणतया तत् गुरुः भवति यद्यपि पादस्य यद्यपि लघुः अस्ति पादस्य अन्ते इति कारणात् तत् गुरुः कदाचित् भवति इत्युक्ते विकल्पेन भवति तत् वयं दृढतया वक्तुं न शक्नुमः नमामि इति अस्ति तत्र मि इति लघु अक्षरम् एव किल परन्तु यदा कदा गुरुः अपि भवितुम् अर्हति किमर्थम् इत्युक्ते नमामि इति अक्षरात् अनन्तरं दण्डः वयं पश्यामः इति कारणात् इत्युक्ते किं पादस्य अन्ते अस्ति इति कारणात् गोविन्द
तत्रापि सम्बोधनप्रथमायाम् अस्ति इन्द इति अस्ति. This, if you look at this, inda is a samyuktaksharam, right? So this, in this case, inda is a laghu aksharam only, inda. But because it is coming at the end of the pada, it can be a guru aksharam. It can be a guru aksharam. अतः मया अतः लिखितं संयुक्ताक्षरं लघुः वा दीर्घः अथवा गुरुः वा भवितुम् अर्हति, परन्तु तस्मात् पूर्वम् अक्षरं गुरुः एव. कृपया एतस्मिन् विषये प्रश्नाः सन्ति चेत् कृपया पृच्छन्तु अधुना. प्रश्नः अस्ति महोदय. अस्तु महोदय. यदि पादस्य अन्ते हलन्ताक्षरम् अस्ति चेत् किं भवति? साधारणतया तदपि भवति किल. पादस्य अन्ते हलन्तं भवति. तत्र वयं तद् तत्र यथा गम कम तादृशम् आगच्छति चेत् वयं नियमानुसारं कुर्मः. नो चेत् तत् इति पादस्य अन्ते तत् इति तद् तस्य पूर्तिः भवति, श्लोकस्य पूर्तिः तत् इति पदं भवति, अन्तिमपदं भवति. तत्र तत् इति साधारणतया तद् तत् इति एकमेव अक्षरं. तत्र तत् पादस्य अन्ते इति तद् यद्यपि लघुः भवति तद् नियमानुसारं लघुः एव, परन्तु यत् पादस्य अन्ते भवति इति कारणात् तद् गुरुः भवति. So if we qualify an akshara as laghu, so in this case tat, so if you take tat as an example, this tat is technically a hrasvasara yuktani aksharani only, no? Takaraha, akaraha, punaha, ardha takaraha. So that all is counted as one aksharam, right, Mahodaya? So it is technically a hrasvaswara yuktani aksharani, atah laghu aksharani eva, laghu aksharam eva. Parantu because it is coming at the end of the pada, it becomes a guru. So this is a tricky rule, because not always, this rule is not applied always, but many times what I'm hearing from other YouTube videos and what reading, many times even if a laghu aksharam, any laghu aksharam in the end of the pada becomes a guru. धियो यो नः प्रचोदयात् इत्यस्ति. यात् इति गुरुः एव. दीर्घस्वर युक्तानि अक्षराणि अस्ति किल. यात् इति. यात् इति सम्पूर्णतया एकमेव अक्षरं दीर्घ एकमेव अक्षरं गुरुः. गुरु अक्षरम्. अस्तु, धन्यवादः. क्षम्यतां महोदय, भवता उदाहरणं दीयते शिव प्रेमपिण्डं भजे वक्रतुण्डं. सो तुण्डं, सो तत्र मकार आगच्छति, and I think संयुक्ताक्षर. So we will look at more examples. So tundam tatra makaraha. So there it's a guru only, no, because dam is here. You go with the second rule. There is anuswaraha, na. So dam is anuswaraha, no. Makaraha, ardha makaraha is anuswaraha. So by the second rule, it default becomes a guru akshara. So the second and actually the first and second are quite intuitive. If you think about it, any dirgha swara or dirgha aksharam, default you will want to call it guru only. Same thing with visarga, or so with or aha. So aha, it takes a longer time to pronounce it. Athava tadapi guru eva. Parantu the key is in the third and the fourth. ह्रस्वस्वरात् अनन्तरं संयुक्ताक्षरं भवति चेत् तद् ह्रस्वस्वरः गुरुः भवति. तावदेव. That is the only confusing rule, plus the last one. यद्यपि लघु अक्षरं तद् भवति चेत् पादस्य अन्ते यथा तद् दृश्यते तद् गुरुः भवति.
just because it comes at the end of the pada. So even when you are singing a shloka or when you are reciting a shloka, many times if you watch, so if you, this is my own experience, bhavatbihi api tad anubhoktum shakyate. साधारणतया ईकारन्त स्त्रीलिंग पदस्य संबोधन प्रथमा इकारः भवति किल, हे लक्ष्मी हे सरस्वती इति। परन्तु वयम् अधिकतया यदा तद् पादस्य अन्ते भवति चेत् संबोधन प्रथमायां सरस्वती वा लक्ष्मी इति भवति चेत् वयं किं कुर्मः इत्युक्ते यदा पादस्य अन्ते भवति किञ्चित् वयं समयः स्वीकुर्मः किल, तादृशं तद् अपि तत् वयं स्मर्तुं शक्नुमः। तादृशं यद्यपि लघु अक्षरं भवति पादस्य अन्ते तद् गुरुः भवति। उच्चारणे गुरु अक्षरं सर्वदा दीर्घरूपेण वक्तव्यं वा? कृपया पुनः वक्तव्यं महोदय। उच्चारणे उच्चारणसमये अत्र प्रथमः द्वितीयः नियमं स्वीकुर्मः चेत् आ ई एतत् उदाहरणरूपेण अस्ति, तत्र दीर्घमस्ति आ ई गम कः इति। परन्तु कृष्णः तत्र कृ इति गुरुः भवति। सत्यं तस्य कथम् उच्चारणं भवति? तत्र मात्राकालम् एकमेव, परन्तु तत् गुरु अक्षरं कृ इति एकमेव मात्राकालम् अस्ति तस्य। इष्णः इत्यस्य इष्णः इत्यस्यापि एकमेव मात्रा। मात्रा गणना यथा वयं पश्यामश्चेत्, नाट् टु कन्फ्यूज, वी आर नॉट टॉकिंग अबाउट मात्रास् हियर। मात्रा इति पूर्वस्मिन् वर्गे किञ्चित् अस्माभिः पठितं। मात्रा इत्यस्य अर्थः द टाइम टेकन टू प्रोनाउंस दैट सिलेबल। तत्र किं वदामः, अङ्गुल्यानां ताडनसमयः भवति। तत्र यथा वयं वदामः कृ श्नः इति, परन्तु गो गो इति मात्रा द्वयं भवति। गोविन्दः इत्यत्र मात्रा द्वयं भवति। तत्र कृष्णः इति पदस्य मात्रा यथा वयं स्थापयामश्चेत् कृ इत्यस्यापि एकमेव, श्नः इत्यस्यापि एकमेव। परन्तु गुरुलघु गणने तद् केवलम् अक्षराणां गणनमेव, मात्रा गणनं नास्ति अत्र। अतः इट इज नॉट अबाउट द टाइम टेकन टू प्रोनाउंस, इट इज जस्ट अबाउट द अक्षर ओनली। अतः कृ इत्यस्य गुरुः भवति इष्णः इत्यस्य लघुः। इष्णः, अत्र इष्णः इत्यस्य गुरुः एव, परन्तु इष्ण यथा वयं स्वीकुर्मः हे कृष्ण इत्युक्ते तत्र वयं कृ इत्यस्य गुरुः भवति, इष्ण इत्यस्य लघुः भवति, हे कृष्ण इति। So it is really about the aksharam itself, not about the time or the duration. अनन्तरं कदाचित् वयं संबोधन प्रथमायां हे कृष्णा इति वयं वदामः, तत्र प्लुतः भवति। तद् प्लुत स्वराणां विषये अहं सम्यक् न जानामि, परन्तु तत् साधारणतया गुरुः एव। तत्र तद् दत्तं, तत्र कुत्रापि मया न दृष्टम्। एकस्मिन् जालपुटे मया दृष्टं प्लुतस्वराः गुरु अक्षरं। तद् इंट्यूटिव्ली अपि वयं ज्ञातुं शक्नुमः। परन्तु तत्रापि अस्ति दीर्घस्वरः, दीर्घस्वरयुक्तानि अक्षराणि इति गुरुः। अतः कृष्णा इति यथा वयं प्लुतस्वरेण वदामः तत्र गुरुः एव। परन्तु साधारणतया वयं न पश्यामः किल प्लुतस्वरे। किञ्चित् अभ्यासं कुर्मः। प्लुता इस् दीर्घमेव किल? न Even
अधिकतया pronounced. न इष्ण कृष्ण इति वयं वदामः चेत् हे कृष्ण इति तत्र कृ इत्यस्य गुरुः भवति। किमर्थम् इष्णः संयुक्तः अस्ति इति कारणात् तस्मात् पूर्वं यत् कृ तत्र तिष्ठति तद् गुरुः भवति। इष्ण इति लघु अक्षरं तदेव मया उक्तं। The samyukta aksharam itself can be a laghu or a guru aksharam. Just because it is a compound letter, it need not be guru. So ishna iti guru eva. Atra visargah asti iti karanat tad guruh bhavati. Tatra pashyatu dvitiya niyamah pashyatu yatha visargah asti chet tad guruh bhavati. Is this rule clear? महोदय अस्तु महोदय। महोदय अस्तु महोदय कृपया उच्यताम्। the previous slide, the previous slide, padan the namami iti padasya ante mi iti hraswa akshara bhavati, so it should be a lagu. But bhavan uktavan prayah eva it is lagu, but sometimes it can be something else. Are they niyamas? So it apparently it is in the sutra for each chandas. That is something out of the scope of my mind. So namami iti sadharanatya adhikataya पादस्यान्ते लघु अक्षराणां गुरुः एव भवति अधिकतया। यदा there are exceptions where it can still be counted as a laghu. That's all. Okay. अस्तु किञ्चित् अभ्यासं कुर्मः। तद् सम्यक् मनसि तिष्ठति अपि। अस्तु मयूराधिरूढं महावाक्यगूढं मनोहारि देहं महच्चित्तगेहं महीदेवदेवं महावेदभावं महादेवबालं भजे लोकपालम् इति सुब्रह्मण्यभुजङ्गस्य श्लोकः। तत्र अहम् एकवारम् करोमि। म इति अस्ति अक्षरं, तद् ह्रस्वाक्षरम् इति कारणात् तद् लघुः भवति। यू इति दीर्घाक्षरं भवति इति कारणात् गुरुः भवति। रा दीर्घाक्षरम् अतः गुरुः भवति। धि इति अस्ति, तत्र धि इति लघु अक्षरं भवति। रू इति पुनः तद् गुरुः भवति। डम् डम् इति अनुस्वारः अस्ति इति कारणात् गुरुः भवति। पुनः मा लघुः, हा गुरुः, वाक् तत्र पश्यतु वाक्य इति अस्ति। क्य इति संयुक्ताक्षरम्। So whatever aksharam comes here will be a guru aksharam, but here it is also because va is a dirghaksharam. So mahavakya, this kya itself tatra samyuktaksharam eva laghu aksharam asti. So once again the samyuktaksharam can be laghu or guru. The letter before the samyuktaksharam becomes the tricky one. Punah gu iti गुरुः, डम् ढम् इति गुरुः गुरु अक्षरं भवति। अतः we see a pattern here. लघुः गुरु गुरु, लघुः गुरु गुरु. So we see a pattern here. तादृशं पुनः केनापि प्रयत्नः क्रियते वा? अहं कर्तुम् इच्छामि महोदय। अस्तु महोदय। रुक्मिणी महोदय कृपया क्रियताम्। मा द्वितीयपादे मा मनोहारि देहं
मा इति लघु लघु नो इति गुरु हा गुरु रि is लघु. One second. Ha is Guru. Okay. Ri is Ri Laghu. is लघु. दे is गुरु. हम अपि गुरु. Then mahachitha geham. Ma is laghu. Hat chittam, since because of that ha becomes guru. So we will be tempted to put ha as a Laghu Aksharam, but because it is coming before a Samyukta Aksharam. So if you look at Ichi, it is Ich plus Ich plus E. अतः व्यञ्जनद्वयम् अस्ति इति कारणात् तत् संयुक्ताक्षरं भवति. व्यञ्जनद्वयम् अस्ति, कृपया पश्यन्तु, व्यञ्जनद्वयम् अस्ति इति कारणात् तद् संयुक्ताक्षरं भवति. अतः तद् संयुक्ताक्षरात् पूर्वं यद् भवति तद् गुरु अक्षरं भवति. पुनः यस् महोदय, कृपया उच्यताम्. So chi api by itself has a laghu, parantu so here itta iti asti. Itta samyuktakshara. पुनः इत् तकारः अनन्तरं पुनः तकारः अनन्तरम् अकारः किल. सो इत्त इति कारणात् तद् किं भवति, गुरु भवति. And then itta becomes laghu. किमर्थं? Because even though this is a samyukta aksharam, it is only a laghu aksharam. ह्रस्व अकार एव भवति तत्र. So the swara component is hrasva. So geham. Geham is a guru and guru. Geham. Guru. Ham is with anuswara. So it is a guru akshara. केनापि अन्यः क्रियते वा? गृहकार्यरूपेण अपि स्थापयामि महोदय. कृपया क्षम्यतां महोदय, हम् इति अनुस्वारेण सह नास्ति किल, मकारेण सह अस्ति. अर्धमकारः इति वयं यथा पादस्य अन्ते यथा अर्धमकारः भवति तद् वयम् अनुस्वारस्य प्रयोगः न कुर्मः किल. आमामाम्. तथा एव यदि प्रथमपादं स्वीकुर्मः मयूराधिरूढं, तदनन्तरं महावाक्यगूढम् अस्ति. महावाक्यगूढम् इत्यस्मिन् स्थाने यदि किमपि अहम् इति भवति चिन्तयतु. मयूराधिरूढम् अहम् इत्यस्ति चेत् रूढं तत्र अनुस्वारस्थाने मकारः भवति. तस्मिन् समये किं भवति? ढम् इति. महोदय, तत्र किं वदन्ति इत्युक्ते ढम् इति शब्दः यथा मकारेण सह यथा वयम् उच्चारणं कुर्मः चेत् एव तद् दीर्घाक्षरमेव, तद् गुरु अक्षरमेव. विसर्गः यथा आगच्छति, यथा तत्रापि उपध्मानीयः वा जिह्वामूलीयः वा अनुस्वारः वा अर्धमकारः वा कुत्रापि तद् दृश्यते, तद् गुरुः एव. अस्तु. पुनः केनापि क्रियते वा? वालंटियर कुर्वन्ति वा? अस्तु प्रशांत महोदय, कृपया क्रियताम्. न लघु हि गुरु द ए लघु दे
They. Guru, and then Va is then Laghu. Va is Laghu. Screen न दृश्यते महोदय. Screen न दृश्यते वा? अहं दृश्यते. दृश्यते. Drishyam. I can only see. पुनः they. They Guru. Vam Anuswarah Tadartham Guru. Guru. Amu. पुनः अन्येन क्रियते वा? Okay. Okay. Ma Laghu. Ha Guru. Ve Laghu. No. The. So Ve is also in Sanskritam. A, I, O, Au are all Dirghaksharani. इत्युक्ते ते सर्वे अपि गुरु अक्षराणि. Guru. Laghu. Guru. The Laghu. Bha. Guru. Vam Anuswarah Tadartham Guru. गुरुः भवति. अनन्तरम् अग्रिमपङ्क्तिः अपि किञ्चित् सुलभमेव, परन्तु अहं किं करोमि, किञ्चित् गृहकार्यरूपेण पुनः स्थापयामि. अग्रिमश्लोकं किञ्चित् सम्यक् भवति, किञ्चित् क्लिष्टकरं भवति. इतोपि प्रसिद्धः श्लोकः एव. तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुम् इहार्हसि इति श्लोकः भगवद्गीतायाः श्लोकः एषः. केनापि क्रियते वा? हर्षा महोदय कृपया प्रयत्नः क्रियताम्. लघु. No, not laghu. Sma gacchati chet. Yeah, संयुक्ताक्षरा गच्छति चेत् ta is guru. Sma api guru. So sma is what? So this is one full guru akshan. Yes. Cha api guru. So I guess because okay, I think I should have said this. I should myself have said this before. The first step, prathama sopanam tu aksharanam vibhagah. Anantaram guru laghu vinyasaha. Prathamam we will split the aksharams. Then we will start. Then we will place guru or laghu. Parantu kalakramena tat झटिति आगच्छति. परन्तु यथा वयम् अध्ययनं कुर्मः प्रथमं वयं तादृशं कुर्मः. स्मा इति द्वितीयाक्षरम्, अनन्तरं गुरु. अस्तु. स्त्रम् अपि गुरु. स्त्रम् अपि गुरु. प्र अपि गुरु. कथं? Pra iti akshara, it is one letter. This becomes a laghu akshara only because kimartham ityukte tasmat anantaram kimapi samyuktaksharam nasti. Pra iti samyuktaksharam eva. Pakara, rakara, akaranam sanyogaha. Parantu that itself is a laghu aksharam only. Tatra kenapi kasyapi prashnah asti va? Pra iti laghu aksharam eva. But there is like it's not why is it not sanyukta? Like, that is. Why is it a sanyukta aksharam? Because we are adding pa and ra, no? Pra. It is a sanyukta aksharam, but it is a laghu aksharam. The rule is for the aksharam before the samyukta aksharam.
The Samyuktaksharam itself can be Laghu or Guru. Laghu. Could you repeat again? Prama. Sorry. Yes, I'll repeat this again. The Samyuktaksharam itself can be Laghu or Guru, depending on what swara it takes. So if it is pra, then it will be a Guru Aksharam. If it's pra, it can be a Laghu Aksharam. But always the Aksharam preceding will be a Guru Aksharam. Okay. Dhanyavad. Ma Guru. Anam api Guru. Te api Guru. Ka api Guru. Arya ya api Guru. Irya. Guru. Again Guru. Ka. Rya. So this is a Guru Aksharam. Kar. Guru. Irya is a Laghu, kintu Sanyuktakshara agachati chet. Previous aksar will be Guru. Yes. Vya, So Laghu. because Vya is a Samyuktaksharam, Irya, although Irya is a Laghu Aksharam, it becomes a Guru Aksharam because of this letter, Vya. Vya. Vya is Laghu. Va is Guru. So although Va is a Laghu Aksharam, because Sthi is a Samyuktaksharam, it becomes a Guru Aksharam. Sthi. Sthi is a Laghu. Tau is a Guru. Shall I proceed or anyone else needs to do? Yes. Kenapi anyaha kriyate va? Anyena kriyate va? Aham karomi. Aham karomi. Mahoday, कृपया उच्यतां महोदय. You said like pra, that would be Laghu, but if it is pra, then it is Guru. If it is pra, it becomes Guru. If it is pra, it is a Laghu Aksharam. Pra. Okay. But then here, like this after ra, ya, where you put the question mark and then vya. Vya is like... No. The reason I put a question mark here, Irya, is it can easily be mistaken for a Laghu Aksharam. So I just wanted to bring everybody's attention here. So this will be, I just put it, not because I didn't know or anything, just to catch somebody's attention, I put it because it will appear to be a Laghu Aksharam. Parantu tatra vya iti samyuktaksharam agrimam asti iti karana tad aksharam guruhu bhavati. Tavade. Dhanyavad. Rajeshri Mahoday, uchyatam kripaya. Nya iti. Nya Guru. Tatra tadapi samyuktaksharam eva kila. Tad Jakara Nyakara Sayogaha Anantaram Id Nya Anantaram Tatra Antarlinam Asti. Ataha Guru Aksharam. Guru. Anantaram Punaha Guruhu. Laghuhu Guruhu. Twa Guruhu. Astu. Sha Guruhu. Tatra Shastra iti asti chetapi. Tad Guruhu eva bhavati. Tatra Stra iti asti. Is Sakaraha, Takaraha, Rakaraha, Akaraha. Tatra Antarlinaha bhavanti. Ataha Tasmat Purvaksharam Guruhu eva. Anataram Stra. Laghuhu. Vi Laghu. Vi Laghu. Laghuhu. Dha Guru. Dha Guruhu. Guruhu. No Guruhu. Guruhu. Tam iti samyuktaksharam. Parantu tad anuswaraha asti.
अतः गुरुः क लघुः लघुः न कथं लघुः क इर्म न न गुरुः भवति इर्म अस्ति तदपि तदेव तावदेव I think now you got it. So irma ati asti iti tatra samyuktaksharam asti iti karanat this is where the confusion will come. Yadyapi tat laguhu iva bhasate guruhu eva. गुरुः अस्तु गुरुः Irma iti तद् लघुः laguhu eva because this samyuktaksharam itself can be a laghu aksharam or a guru aksharam. Anantara another example. कर्तु क गुरुः irtu laguhu Irtu laguhu mi laguhu ha guruhu अनन्तरं पुनः इर्ह इति अनन्तरम् अस्ति इति कारणात् तस्मात् कारणात् अपि गुरुः एव अस्तु तदनुसृत्य अपि irh laguhu si lagu it is a laghu but it becomes a guru akshara because it is at the end of the pada अस्तु तदेव ट्रिकी विषयः तत्र चमत्कारकर विषयः तत्र अनन्तरं एकः शब्दः एकः क्षणं कृपया तिष्ठन्तु अनन्तरं महोदय 1 second महोदय So if you look at this is one padam, this is dvitiya padaha, this is tritiya padaha, this is chaturtha. Tatra in each padam, if you look at the fifth letter, it is a laghu aksharam, right? The fifth aksharam is a laghu aksharam, right? Sadharanataya, this is one of the lakshanas of Anushtup Chandas. That we will talk about that later. So if you look at the fifth, it becomes the Laghu right? It is in each pada, the fifth letter is a Laghu Akshar. And the sixth is always a guru in all these cases, if I'm not wrong. 3, 4, 5. Yes. So the sixth is always a guru akshara in all the padas. This is also an added feature. So we'll be talking about Anushtup Chandas. You will understand this much better. तत् यत् साक्षात् कोविद पुस्तकात् स्वीकृतं यथा समयः प्रायः अधिकतया नास्ति अतः अहं किं करोमि अहं गृहकार्यरूपेण अहं स्थापयामि कोविद पुस्तके एव अस्ति अतः ममापि मम कोविद परीक्षायामपि एकः प्रश्नः आसीत् केवलम् एकमेव पदं तत्र दत्वा लघु गुरु चिह्नं स्थापयतु इत्येव प्रश्नः अनन्तरं this is a slightly I would say the next level of complexity tatra now we have done two things prathamam aksharanam ganana abhavat anantaram tesham laghu guru vinyasah abhavat laghu va guruhu va iti vayam
स्थापितवन्तः। तृतीयसोपाने वयं सर्वं मिलित्वा पैटर्न्स् पश्यामः, तदेव तृतीयसोपानं। तत्र कथं पैटर्न्स् वयं तद् पश्यामश्चेत् साधारणतया every 3 अक्षरास् form a gana. गणः इत्युक्ते every 3 अक्षरास् form a constellation of 3 अक्षरास् form a gana. Tatra in what permutation combination are the laghus and gurus in each gana iti anusrutya tad ganasya किं वदामः गणस्य परिचयः भवति. Identity of the gana is based on the unique permutation and combination of laghu and guru aksharas. उदाहरणार्थं वयं पश्यामः. I'll explain the tables later, so easy to remember. Ya ganaha iti asti. Tatra always, tatra sada sarvada prathama aksharam laghu. Anantaram dvitiya tritiya अक्षरे गुरु अक्षरे भवन्ति. पुनः पश्यन्तु रगणः इति अस्ति. रगणे मध्य अक्षरं लघुः, मध्य लघुः इति वयं वदामः. प्रथम तृतीय अक्षरे गुरु अक्षरे भवतः. पुनः तादृशमेव तगणे अन्त्य लघुः इति वयं वदामः. अनन्तरं न गणे entirely it is laghu akshar. All the 3 are laghu. So if all 3 are laghu, then it becomes a nagana. So first is vayam yatha vayam laghu guru iti aksharat upari yatha vayam sthapayamah, we will separate it as 3 letters. 3 aksharams will form one gana. Now we'll have to decide what that belongs to. Is it a yagana or a ragana or a tagana or a nagana? Is it a bhagana or a jagana or a sagana or a magana? So there are ashtaganaah vartante. Tesham nama ekeka aksharam eva. Ya ra ta na bha ja sa ma iti tesham nama. या इत्यस्मिन् गणे आदि लघुः भवति, र इत्यस्मिन् गणे मध्य लघुः भवति, त इत्यस्मिन् गणे अन्त्य लघुः, न गणे सर्वत्र लघुः. पुनः भ इति गणे आदि गुरुः अनन्तरं लघुः लघुः. जगणे मध्य गुरुः प्रथम द्वितीय अक्षरे गुरु अक्षरे भवति. अनन्तरं सगणे अन्त्य गुरुः प्रथम द्वितीय अक्षरे लघु अक्षरे भवति. अनन्तरं मगणे अपि मगणे सर्वत्र गुरुः. तत्र पैटर्न वयं द्रष्टुं शक्नुमः. If you remember the table, you just have to remember this column yaratana bhaja sama. If you remember this table, the first thing is for the yaratana, you have to put the u here first. Then diagonally you have to keep putting the u. That's why I put this diagonal here. Everything else becomes a guru akshar. So to remember the first table, you have to remember the first table is for laghu, the second table is for guru akshar. Okay. So taking laghu into account, the first letter in the first gana, only the first letter is laghu. In the second gana, only the second letter is laghu. In the third gana, which is tagana, only the third letter is laghu. In the fourth gana, in the nagana, all of them become laghu akshar. So if you learn to write the table by heart, if you learn the table by heart, you can just draw it. This is how I did it in the exam. Parantu yatha kinchit vayam इतोपि काव्यरीत्या यथा वयं श्लोकरूपेण यथा वयं स्मर्तुम् इच्छामश्चेत् तत्रापि श्लोकः अस्ति.
आदिमध्यावसानेषु यरतायान्ति लाघवम् भजसा गौरवं यान्ति मनौ तु गुरुलाघवम् इति श्लोकः एकः प्रथमः श्लोकः. So if you can remember this श्लोकम्, that is why पुनः पुनः वयं वर्गात् आरम्भे वयं एतेषां श्लोकानाम् अध्ययनं कुर्मः. आदिमध्यावसानेषु तत्र आदि मध्य अवसानेषु अन्ते यरता यरता यान्ति लाघवम् लाघवम् इति लघुः इति सूचयति. आदिमध्यावसानेषु यरता यान्ति यरता यान्ति लाघवम् भजसा गौरवं यान्ति गुरुः आदिगुरुः मध्यगुरुः अन्त्यगुरुः भजसा गौरवं यान्ति मनौ मनौ तु गुरुलाघवम् म गणे सर्वत्र गुरुः न गणे सर्वत्र लघुः. So if you want to remember it like a STEM educated person, then you can remember it with the tables. And tatra yaratana iti sthapayantu, bhajasama iti sthapayantu, anantaram laguhu prathamam, anantaram dvitiya sthane laguhu, tritiya sthane laguhu, sarvatra laguhu. Anantaram bhajasama iti sthapayantu, tatrapi prathama sthane guruhu, dvitiya sthane guruhu, tritiya sthane guruhu, anantaram makane sarvatra guruhu. No chet kinchit kavya रीत्या स्मर्तुम् इच्छन्ति चेत् श्लोकं कण्ठस्थं कुर्वन्तु तावदेव. अनन्तरम् इतोपि रुचिकरश्लोकः अस्ति यमाता राजभानसलगम् इति. किञ्चित् तद् प्रहेलिकारूपेण वर्तते किल, यमाता राजभानसलगम् इति. तत्र य मा ता रा ज भा न स लगम् इति अक्षर विन्यासः. अनन्तरं वयं द्वितीय सोपाने किं कुर्मः, लघु गुरु स्थापयामः किल. य लघुः, मा गुरुः, ता गुरुः, रा गुरुः, ज लघुः, भा गुरुः, न लघुः, पुनः लघुः, पुनः लघुः, अनन्तरं गम् इति गुरु. तत्र वयं किं इतः पूर्वं मया किम् उक्तम् इत्युक्ते त्रीणि अक्षराणि वयं स्वीकुर्मः. This becomes one gana. This is one gana. So in this gana, in this gana, the first is laghu aksharam. Ataha yaganaha. So then we have to count these three as one gana, just to remember, just to decodify this. So if we count these three as one gana, all the three are guru here, so it becomes maganaha. Then if you count these three as one gana, then here antya laguhu, so it becomes tagana, and so on. So let me explain this. So for example, I'm just take randomly, you take these three. So here all three are laghu, so it becomes naganaha. So this way also you can remember. So what is nagana, where all three are laghu? What is maganaha, where all three are guruhu? What is taganaha? Starting from ta, we have to go up to three. Ta ra ya ma ta raja, ta raja. So what is taganaha? Antya laguhu iti taganaha. This we can use this also. It depends on us. We can use either which way to remember this. You can simply remember it the table way, or you can use this prathama shlokam, which I found most useful, or you can remember yamata rajabhanasalagam and decodify it. Kenapi margena vayam tat smartum shaknumah. Mahodaya, the second table or help for the antima gana gam katam. So we'll do this, right? So we'll take this ga. So gum is, you have to just take gum.
La api, there are no three. Then it is only, yeah, because, so if you take Sakana, right? So Sakana is all these three together. Yes, yeah, but for Lagana, there are no, there are only two. No, there is no Lagana, right? So that is, these are just Oh. dummy, these are just dummy ones. Okay, like it's These are just dummy ones. Yes, sorry. Okay. Okay. All right. Okay. Yeah. There only those are 10 letters. तत्र उत्तमः प्रश्नः तद् मया न दृश्यते so this becomes the last one महोदय कृपया उच्यतां क्षम्यतां महोदय तत्र ल इति लघुः ग इति गुरुः इति सूचयति किल आम् सत्यं yeah so they are not just yes la iti laguhu gam iti guru अनन्तरं वयं यथा वयं किञ्चित् वयम् एतस्य अभ्यासं किञ्चित् कुर्मः इति चेत् तद् लाभाय भवति अनन्तरं तदपि कोविदपुस्तकात् एव सम्भवः प्रथमम् अहं करोमि सम्भवः इति अस्ति सम् इति अनुस्वारसहित अक्षरम् इति कारणात् गुरुः भवति भ इति लघुः भवति भवः इति वः इति गुरुः भवति विसर्गसहित अक्षरम् तो अत्र पैटर्न दृश्यते किल 3 letters form 1 gana so so guruhu laguhu guruhu so we have to go back to the previous table or we have to remember the table to remember which gana it is. I think it is ragana from my memory, so I remember it the table way, so it becomes easy. So madhya laguhu iti ragana. So this is ragana. So this is how we have to do the home. Can you go to the table? Can you go to the table, please? Table? Yeah. Can you go back to the table? Can you? Yes, sure. Thank you. पुनः केनापि एतत् क्रियतां दन्तोष्ठौ इति अस्ति किल Can I try? अहं करोमि महोदय कृपया क्रियताम् so guruः गुरुः एव तौ अपि गुरुः एव so सर्वत्र गुरुः नकारः so it नकारः मकारः मगणः मगणः so it becomes a magana तत्र वयं किं कुर्मः एकवारं तत्र श्लोक एतत् वयं तत्र कृपया तत्र केनापि क्रियताम् अत्र so we have in this श्लोकं ततः पूर्वं यदा वयं अस्माभिः दृष्टं तस्मात् शास्त्रं प्रमाणन्ते कार्याकार्यव्यवस्थितौ ज्ञात्वा शास्त्रविधानोक्तं कर्म कर्तुं यासि तत्र वयं अक्षरत्रयं स्वीकृत्य तेषां गणनाम वयं वदामः तत्र त स्मा छ अस्ति किल तस्मात् छ इति तत्र so we'll take 3 so every 3 so it does not matter if the last the if the fourth letter is the end of one word वयं किं कुर्मः प्रति अक्षरत्रयं स्वीकृत्य वयं एकं गणं निर्माणं कुर्मः तादृशमेव whatever is left out that goes to the next word or it's just no it does not go in the next one so the sutram apparently the sutram for each vritti covers that also
So it won't be, it will just stay alone like that. So when we describe one of the chandas in the next class, we will understand that better. So tatra pashya kripaya gana nama vadantu tatra. So what we have done is prathama sopane aksharanam ganana punaha atah vibhajanam द्वितीय सोपाने लघु किं तद् लघुः वा गुरुः वा इति अस्माभिः स्थापितं तृतीय सोपाने अक्षरत्रयं मिलित्वा तद् गणस्य नाम वयं स्थापयामः तत्र कृपया केनापि उच्यन्ते वा तत्र all three are so for that we have to group by 3 aksharams form one gana. Now we have to decide the name of the gana. So all three are gurus here. Ataha Maganaha. Maganaha. Anantaram. So madhya lagu. Raganaha. Maganaha. Anantaram Maganaha. Satyam. Maganaha. Maganaha. पुनः मगणः किल जगणः this becomes a किमर्थम् इत्युक्ते मध्य गुरुः याराताना भाजा साम अतः जगणः this is left out, it can just be left out, it will not be counted with the next one. मगणः मगणः सगणः तत्र कृपया पश्यन्तु सगणः अन्त्यगुरुः याराताना भाजा साम अन्त्यगुरुः सो सगणः मगणः so this becomes पुनः मगणः जगणः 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 जसम then becomes जगणः. So now we know the names of the ganas. So using this, Mahodaya, eka prashna. So tatra prathama bhade prathama the first padam tasmat shastram. Did you include it in the second gana? You did, right? Stram pra ma iti. yes. So if you the blue lines, the blue lines are. Yeah. So once you have once you have made the notation as guru or laghu, you don't have to go by the actual aksharas. You just have to count the number of gurus or laghus into each gana. Tavadev. Okay. Dhanyavad. Dhanyavad. Atra स्थगयामः. गणानां विभाजनं किमर्थं कुर्मः एवं करणीयं चेत् किं प्राप्नुमः तद् महोदय किम् इत्युक्ते प्रति छन्दसः नाम लक्षणमपि तद् गणस्य नाम अनुसृत्य भवति अतः यथा वयं तत्र उदाहरणार्थम् अग्रिमवर्गे वयं पठामः परन्तु अपि यथा स्याद् इन्द्रवज्रा यदि तौ जगौ गः इति भवति तौ जगौ गः इत्युक्ते तगणः तगणः जगणः पुनः गौ गगणः गगणः इति भवति तादृशं भवति चेत् तद् इन्द्रवज्रा इति वयं ज्ञातुं शक्नुमः धन्यवादः It is amazingly knit so well. गणितशास्त्रमिव दृश्यते सत्यं परन्तु सर्वं कृत्वा ते वदन्ति ऋषयः मुनयः कवयः एतत् न चिन्तयन्ति एव मुखात् सर्वम् आगच्छति although it is perfectly mathematical intuitively सर्वम् आगच्छति इति That's why they are kavayah. धन्योस्मि
महोदय गतकक्षायाः स्लैड्स् स्थापितम् महोदय अधुना विलम्बेन एव स्थापितं गतकक्षायाः मया स्लैड्स् न विलम्बेन एव स्थापितं परन्तु स्थापितम् अद्य स्थापितं मया ओके ओके सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ॐ शान्तिः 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 सर्वेभ्यो शुभरात्रिः ధన్యవాదాలు धन्यवादः धन्यवादः महोदय ధన్యవాదాలు